देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवम्। ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। देव द्विज गुरु प्राज्ञ पूजनं शौचम् आर्जवम् ब्रह्मचर्यम् अहिंसा च शारीरं तपः उच्यते। देवद्विजगुरुप्राज्ञा देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम् पूजनं शौचमार्जवम्। ब्रह्मचर्यमहिंसा च ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। शारीरं तप उच्यते। देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवम् देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवम्। ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते।